श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणानान्त्वा गणपतिं भवामहे कविं कवीनामुपवस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतभिश्चेदसादनं श्रीमन्महागणाधिपतये नमः। प्रणो देवे सरस्वते वाचे भर्वाजनेपते धेमामभिप्रियपतो श्रीमन्महासरस्वत्यै नमः। गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुदेवताभ्यो नमो नमः। शुक्लां भरतरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नं सुदनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रीकं स्मरामि। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीपदयोर्भो तत्र वा मे धर्मधर्मः। स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तवदन्नित्यं प्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलं। येषां हृदयस्थो भगवान् मङ्गलायतनं वरिः लाभस्तेषां जयस्तेषां कृतस्तेषां पराभवः। येषामिन्दीपरस्यामो हृदयस्थो जनार्दनः आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भोजो भोजो नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते। श्रीमन्लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। शचीवन्दराभ्यां नमः। अरुन्धतीविशिष्टाभ्यां नमः। श्रीसीतारामाभ्यां नमः। सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव इष्टदेवताभ्यो नमो नमः। कुलदेवताभ्यो नमो नमः। समस्त कोटिदेवताभ्यो नमो नमः। आजम्या केशवाज स्वाहा नारायणाज स्वाहा माधवाज स्वाहा। हस्तं प्रक्षाल्य गोविंदाय नमः। विष्णवे नमः। मधुसूदनाय नमः। त्रिविक्रमाय नमः। वामनाय नमः। श्रीधराय नमः। ऋषिकेशाय नमः। पद्मनाभाय नमः। दामोदराय नमः। शङ्करकृष्णाय नमः। वासुदेवाय नमः। वृद्धमनाय नमः। नद्धाय नमः। पुरुषोत्तमाय नमः। अधोक्षजाय नमः। नारसिंहाय नमः। अर्चदाय नमः। जनार्दनाय नमः। उपेन्द्राय नमः। रजे नमः। कृष्णाय नमः। श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तो भूतपिशाचाः एते भूमभारकाः एतेषां विरोधेन ब्रह्मकर्मसमारभे। ओं भूः प्राणानाजम्या मापोद्योतिसम्प्रदं ब्रह्म भूर्भुवस्सुरं ऋतक्षेद्वारकाः परमेश्वरमुद्यस्य श्रीपरमेश्वरः प्रीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते श्रीमन्महाविष्णुपराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्विवारार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे शताब्दे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यः प्रदेशे भगवतालये भगवत्सन्निधौ कृष्णागोदावरीयोर्मध्यप्रदेशे समस्तब्राह्मणहरिहरगुरुजनसन्निधौ अस्मिन् वर्तमानेन स्वस्य श्रीविश्वावसुनामसंवत्सरे उत्तरायणे शिशिरऋतो माघमासे कृष्णपक्षे अस्य प्रथमध्यां शब्दतो वासरः वासरस्तु शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे वङ्गनविशेषनिष्ठायाम् अस्यां शुभदतो अस्य श्रीमान् श्रीमतः गोत्रोद्भवस्य विपिरिशट्टगोत्रोद्भवस्य किरण्मयी नामदेवत्याः यजमानस्य विश्वक्सेन स ऋषि गोत्रोद्भवस्य किरण्मयी नामधेयस्य यजमानस्य सहकुटुम्बस्य सभान्धवस्य सरक्षकस्य आयुष्याभिवृद्ध्यर्थं धर्मार्थकाम्यमोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यार्थफलसिद्ध्यर्थं यजमानस्य सम्पूर्णभक्तिज्ञानवैराग्ययोग्यताफलसिद्ध्यर्थं वंशाभिवृद्ध्यर्थं गोत्राभिवृद्ध्यर्थं शरीर आरोग्यताफलसिद्ध्यर्थं धनकनकवस्तुवाहन पुत्रपौत्राभिवृद्ध्यर्थम् अनन्तनामक सर्वसर्पदेवतानुग्रहकटाक्षयोग्यताफलसिद्ध्यर्थं संकल्पित सर्पसंस्कारपूर्वक आश्लेषाबलिपूजामखाख्यं कर्म करिष्ये। तदङ्गध्यानम् ओं वितकं सर्पेभ्यो हवितष्टुतिष्ठम् आश्लेषा येषां म्रियं च चेदः ये अन्तरिक्षं पृथिवीं क्षयन्ते तेन सर्पासो हवमाकमिष्ठाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवे मनुषञ्चरन्ति येषामाश्लेषा अनियन्ति कामं तेभ्यः सर्पेभ्यो मदमज्जुहोमि। अनन्तनामक सर्वसर्पदेवताभ्यो नमो नमः। ध्यायामि आवाहयामि नवरत्न सिंहासनार्धं पुष्पं समर्पयामि। नवरत्नसिंहासनार्धं पुष्पं समर्पयामि। पादयोः पाद्यं समर्पयामि। हस्तेषु अर्घ्यं समर्पयामि। मुखे शुद्ध आचमनीयं समर्पयामि। स्तपयामि स्नानम्। ओं भद्रं कर्णेभिः शृणुयाम देवाः
भद्रं पश्येमाक्षभिर्यजत्राः स्त्रिरेरङ्गैस्तुष्टनागन्तुष्टनोभिः विषेपदेवहि संयदायुः वस्तु न इन्द्रो रुद्रश्रवाः वस्तु नः पूषा विश्ववेदाः वस्तु नस्तारक्षोहर्ष्टनेमिः वस्तु न बृहस्पतिर्ददातु शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं तर्पयामि वस्त्रम् अभिवस्त्रास्वस्तान्यधेनोः पूजमानाः अभिचन्द्रावर्तमिनो हृण्याभिनो देहजामः वस्त्रार्धम् अक्षदानीं तर्पयामि यज्ञाववेदं परमं पवित्रं पितापतेर्सहजं पुरस्तात् आयुष्यपघ्रियं प्रतिपञ्च शुभ्रं यज्ञाववेदं परमस्तेजः यज्ञाववेदारथम् अक्षदानीं तर्पयामि श्रीगन्धं गन्धद्वारां दरादर्शां नित्यपुष्टाङ्गेशिनीम् ईश्वरेकं सर्वभूतानां त्वामिह वह्वये श्रियम् अलङ्करणार्थं श्रीचन्द्रं समर्पयामि आयनेते परायने धूर्वा आरोहन्त पुष्मिनीः हृदाश्च पुण्डरीकानि सपद्मस्य गृहाच मे सर्परूपीषु ब्रह्मण्यस्वामिने नमः पुष्पे पूजयामि संशरवनभवाय नमः आदिशेषनागाय नमः अनन्तनागाय नमः वासुकीनागाय नमः तक्षकनागाय नमः कर्कोटकनागाय नमः पद्मनागाय नमः महापद्मनागाय नमः सिंहनागाय नमः अष्टमनागदेवतास्वरूपस्य महासुब्रह्मण्यस्वामिने नमः नानाविधपरिमलपत्रपुष्पाक्षतपूजां समर्पयामि धूपमाग्रापयामि वनस्पतिर्भवेत् दिव्ये नानागन्धैः श्रीतः आग्रेयः सर्वदेवानां धूपोऽयं प्रतुह्यतां धूपमाग्रापयामि स्थापितप्रत्यक्ष दीपं दर्शयामि धूपदेवानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यम् ओं भूर्भुवस्सुवः तत्सवितुर्वरेण्यं ओं भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अनन्तनामक सर्वसर्पदेवताभ्यो नमो नमः ओं प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा वदानाय स्वाहा समानाय स्वाहा ब्रह्मणे नमः मध्ये मध्ये पानीयं समर्पयामि उत्तराभुवं समर्पयामि हस्तं प्रक्षालयामि पादं प्रक्षालयामि शुद्धजलादित्यं समर्पयामि ताम्बूलं भोगे बलैश्च कर्पूरैर्नागवल्लीर्दलयितं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रदुह्यतां ताम्बूलार्धम् अक्षतानीं समर्पयामि अथ तेजो आनन्ददिव्यमङ्गलनीराञ्जन दीपम् ॐ सम्राजञ्च विराजञ्च भिश्रीर्याचनो गृहे लक्ष्मीराष्ट्रश्रयामुकेतयामासगुं सृजामसि आनन्दमङ्गलनीराञ्जनं रचयामि నీరాంజనానందరం శుద్ధాచమనీయం సమర్పయామి నమస్కరోమి తల్లి హారతి కళ్ళకద్దుకోండి అధ మంత్రపుష్పం ఓం రాజాదరాజాయ ప్రసంగసాహినే నమా వయం వై శ్రవణాయ కున్మహే స్వమే కామాన్ కామకామాయ మహ్యం కామేశ్వరో వై శ్రవణో దదాతు ఓం దేవదేవాయ విద్మహే అనంతయశాయ ధీమహి तन्नः सर्पः प्रचोदयात् सर्पराजाय नमः अनन्तनामक सर्वसर्पदेवताभ्यो नमो नमः वेदोक्तसुवर्णदिव्या मन्त्रपुष्पाञ्जलिं समर्पयामि अपराध नमस्कारां समर्पयामि अपराध नमस्कारां समर्पयामि पुरसा सरसा दृष्ट्या मनसा वचसा तदा अभ्यां कराभ्यां कर्णाभ्यां प्रणामाष्टाङ्गमुच्यते अनन्तनामक सर्वसर्पदेवताभ्यो नमो नमः प्रार्थनपूर्वक प्रदक्षिणपूर्वक अनेक प्रार्थना नमस्कारां समर्पयामि स्मृत्याजनामोह्यातपः पूजाः क्रियाति जोडनोजायन्ति सद्या वन्दे वचनं मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देवाः परिपूर्णतो स्तुते अनया ध्यानावाहनादि षोडशोपचारसहितं पूजा च भगवान् सर्वात्मकः एतः फलं महा अनन्तनाम सर्वसर्पदेवतः पादारविन्दार्पितमस्तु अद्य बलिप्रदानं करिष्ये प्रथमतः आवाहनम् ओं सर्पमावाहयामि ओं अनन्तमावाहयामि ओं शेषमावाहयामि ओं कपिलमावाहयामि ओं नागमावाहयामि ओं कालीयमावाहयामि ओं शङ्खपालमावाहयामि ओं भूधरमावाहयामि ओं वासुकीमावाहयामि ओं अनन्तमावाहयामि ओं शेषमावाहयामि ओं तक्षकमावाहयामि ओं धनश्रीन्मावाहयामि ओं भीषणीमावाहयामि ओं भ्रामरीमावाहयामि ओं प्रेणोद्घरिमावाहयामि ओं कालरात्रिमावाहयामि ओं यमजिह्वमावाहयामि ओं कुमुद्गतिमावाहयामि ओं विद्युज्जिह्वमावाहयामि ओं कालीमावाहयामि ओं धुतिमावाहयामि ओं यमदूतिमावाहयामि ओं सर्पमावाहयामि ओं आशीविषमावाहयामि ओं दन्तशूकमावाहयामि ओं जवरमावाहयामि ओं धृतराष्ट्रमावाहयामि ओं विरावन्तमावाहयामि ओं दन्तुरमावाहयामि ओं तपसमावाहयामि ओं रोधश्रवसमावाहयामि ओं दोरश्रवसमावाहयामि
ओं ग्रावमावाहयामि एवं अजगरमावाहयामि एवं त्रिदुष्टमावाहयामि एवं पेशलमावाहयामि एवं उपरिकामावाहयामि तार्क्षकमावाहयामि एवं शिखमावाहयामि ओं मधुशिखमावाहयामि एवं ऋणाङ्गमावाहयामि एवं चक्रमावाहयामि ओं विषाङ्गमावाहयामि एवं वज्रमावाहयामि एवं हाह्यमावाहयामि एवं अभ्युतमावाहयामि एवं साण्डमावाहयामि एवं परशुकमावाहयामि ओं कौस्तर्यमावाहयामि एवं मेजय्यमावाहयामि एवं पद्ममावाहयामि एवं महापद्ममावाहयामि ओं कुलिकमावाहयामि एवं कम्बलमावाहयामि एवं वसुमावाहयामि एवं धूम्रकेतुमावाहयामि ओं रेणुकमावाहयामि मणिनागमावाहयामि एवं नागराजमावाहयामि एवं नागपत्नीमावाहयामि एवं नागकन्यमावाहयामि एवं नागपुत्रमावाहयामि एवं नागपौत्रमावाहयामि ओं नागः प्रपौत्रमावाहयामि एवं नागपार्श्वमावाहयामि एवं नागानुपार्श्वमावाहयामि ओं देवगणमावाहयामि एवं असुरगणमावाहयामि एवं गन्धर्वगणमावाहयामि एवं यक्षगणमावाहयामि एवं पितृगणमावाहयामि एवं नागगणमावाहयामि ओं राक्षसगणमावाहयामि एवं पिशाचगणमावाहयामि एवं इन्द्रमावाहयामि एवं अग्निमावाहयामि एवं यममावाहयामि ओं नृत्यमावाहयामि एवं वरुणमावाहयामि एवं वायुमावाहयामि एवं सोममावाहयामि एवं ईशान्यमावाहयामि आवाहितानन्तनाम सर्पसर्पदेवताभ्यो नमो नमः आवाहनं समर्पयामि आसनं परिकल्पयामि बलिप्रदानं समर्पयामि ओं सर्पाय नमः इदं बलिं समर्पयामि ओं अनन्ताय नमः इदं बलिं समर्पयामि ओं शेषाय नमः इदं बलिं समर्पयामि ओं कालीयाय नमः इदं बलिं समर्पयामि नागाय नमः इदं बलिं समर्पयामि शङ्खपालाय नमः इदं बलिं समर्पयामि पूदराय नमः इदं बलिं समर्पयामि ओं वासुके नमः इदं बलिं समर्पयामि महाबलाय नमः इदं बलिं समर्पयामि अनन्ताय नमः इदं बलिं समर्पयामि शेषाय नमः इदं बलिं समर्पयामि तक्षकाय नमः इदं बलिं समर्पयामि तक्षकाय नमः इदं बलिं समर्पयामि फणिन्ये नमः इदं बलिं समर्पयामि ओं धनुश्रे नमः इदं बलिं समर्पयामि भ्रामर्ये नमः इदं बलिं समर्पयामि ओं प्रेणोद्घर्ये नमः इदं बलिं समर्पयामि प्रेणोद्घर्ये नमः इदं बलिं समर्पयामि कालरात्रे नमः इदं बलिं समर्पयामि ओं प्रेणोद्घर्ये नमः इदं बलिं समर्पयामि कालरात्रे नमः इदं बलिं समर्पयामि यमजिह्वाय नमः इदं बलिं समर्पयामि कुमद्वत्ये नमः इदं बलिं समर्पयामि विद्युज्जिह्वाय नमः इदं बलिं समर्पयामि काल्ये नमः इदं बलिं समर्पयामि दूत्ये नमः इदं बलिं समर्पयामि यमदूत्ये नमः इदं बलिं समर्पयामि सर्पेभ्यो नमः इदं बलिं समर्पयामि आशीविषेभ्यो नमः इदं बलिं समर्पयामि दन्तशूकेभ्यो नमः इदं बलिं समर्पयामि जवराज नमः इदं बलिं समर्पयामि धृतराष्ट्राय नमः इदं बलिं समर्पयामि ऐरावते नमः इदं बलिं समर्पयामि दन्तराज नमः इदं बलिं समर्पयामि तमसाय नमः इदं बलिं समर्पयामि धूरश्रवसे नमः इदं बलिं समर्पयामि धूरश्रवसे नमः इदं बलिं समर्पयामि ग्रावाय नमः इदं बलिं समर्पयामि अजगराज नमः इदं बलिं समर्पयामि चितपृष्ठाय नमः इदं बलिं समर्पयामि बेषराज नमः इदं बलिं समर्पयामि उपरकाय नमः इदं बलिं समर्पयामि ओं दार्शकाय नमः इदं बलिं समर्पयामि शिखाय नमः इदं बलिं समर्पयामि अतिशिखाय नमः इदं बलिं समर्पयामि ओं वरुणाङ्गाय नमः इदं बलिं समर्पयामि ओं पिशाङ्गाय नमः इदं बलिं समर्पयामि अजराय नमः इदं बलिं समर्पयामि महाहिमे नमः इदं बलिं समर्पयामि अभ्युदाय नमः इदं बलिं समर्पयामि साण्डाय नमः इदं बलिं समर्पयामि पुरुषूकाय नमः इदं बलिं समर्पयामि कौस्तर्याय नमः इदं बलिं समर्पयामि वशजाय नमः इदं बलिं समर्पयामि पद्माय नमः इदं बलिं समर्पयामि महापद्माय नमः इदं बलिं समर्पयामि कुलिकाय नमः इदं बलिं समर्पयामि कम्बलाय नमः इदं बलिं समर्पयामि वसवे नमः इदं बलिं समर्पयामि धूम्रकेतवे नमः इदं बलिं समर्पयामि रेणुकाय नमः इदं बलिं समर्पयामि मन्नागाय नमः इदं बलिं समर्पयामि नागेभ्यो नमः इदं बलिं समर्पयामि नागपत्न्येभ्यो नमः इदं बलिं समर्पयामि नागकन्येभ्यो नमः इदं बलिं समर्पयामि नागपुत्रेभ्यो नमः इदं बलिं समर्पयामि नागः प्रपोत्रेभ्यो नमः इदं बलिं समर्पयामि नागपार्श्वेभ्यो नमः इदं बलिं समर्पयामि नागानपार्श्वदेवेभ्यो नमः इदं बलिं समर्पयामि ओं देवगणाय नमः इदं बलिं समर्पयामि ओं असुरगणाय नमः इदं बलिं समर्पयामि ओं गन्धर्वगणाय नमः इदं बलिं समर्पयामि ओं यक्षगणाय नमः इदं बलिं समर्पयामि ओं पितृगणाय नमः इदं बलिं समर्पयामि नागगणेभ्यो नमः इदं बलिं समर्पयामि राक्षसगणेभ्यो नमः इदं बलिं समर्पयामि पिशाचगणेभ्यो नमः इदं बलिं समर्पयामि सर्पाय नमः इदं बलिं समर्पयामि सर्पराजाय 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 नमः इदं बलिं समर्पयामि अनन्तनाम सर्पसर्पदेवताभ्यो नमो नमः बलिप्रदानं समर्पयामि हो नागराजाय इदं बलिं गृहेण
सह कुटुम्बं मां रक्ष रक्ष सर्पशापनिवर्ते निवर्तय रोगान्नाशय नाशय पुत्रान् देहि देहि वरदो भव अनन्तनाम सर्पदेवताभ्यो नमो नमः बलिप्रधानं समर्पयामि इंद्राय नमः इदं बलिं समर्पयामि अग्नये नमः इदं बलिं समर्पयामि यमाय नमः इदं बलिं समर्पयामि हृदये नमः इदं बलिं समर्पयामि वरुणाय नमः इदं बलिं समर्पयामि वायवे नमः इदं बलिं समर्पयामि सोमाय नमः इदं बलिं समर्पयामि ईशान्याय नमः इदं बलिं समर्पयामि अनन्तनाम सर्पदेवताभ्यो नमो नमः इदं बलिं समर्पयामि बलिप्रदानसमये अनन्तनाम सर्पदेवताभ्यो नमो नमः हरिद्रोदकेन तृप्तिरस्तु अनन्तनाम सर्पदेवताभ्यो नमो नमः हरिद्रोदकेन तृप्तिरस्तु हरिद्रोदकेन तृप्तिरस्तु हरिद्रोदकेन तृप्तिरस्तु हरिद्रोदकेन तृप्तिरस्तु ఈ యొక్క ఆశ్లేష బలిపూజ కార్యక్రమం విభురిశెట్ల గోత్రం కిరణ్మయ్య గారు నిర్వహించారు. వారికి వారి కుటుంబానికి ఈ యొక్క సర్పానుగ్రహం ద్వారా ఎంతో మంచి చేకూరాలను కోరుతూ శ్రీవైదిక ధర్మపీఠం యొక్క ఆధ్వర్యంలో నిర్వహించిన ఆశ్లేష బలిపూజ కార్యక్రమం యొక్క సద్గతి వారికి వారి కుటుంబానికి ఉండాలని కోరుకుంటూ నమో నమః.